गुप्तो कबीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोदितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् वनमानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुगन्वाखण्डपरिषद्दारुणो द्रविणप्रभः सर्वविज्ञासो वाचस्पतिरयो निजः त्रिसामसामगस्सामा निर्वाणं पेशयं विषय संन्यासकृत्यमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिगस्सस्ता कुमुदकुमलेशयः मोहितो गोमतिर्गोप्ता वृषभाक्षो वृषप्रियः हरिवर्ती निवृत्तात्मा संक्षेपक्षेमगुच्छिवः श्रीवत्सवत्सः श्रीवासः श्रीपति श्रीमदाम्बरः श्रीधर श्रीशर श्रीनिवास श्रीनिधि श्रीनिवारणः श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गश्वरानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजयात्मा विधेयात्मा सत्कीर्तिर्चिह्न संशयः मुनीन्द्र सर्वदक्षो रणीशश्शाश्वतस्थिरः मूर्छयो भूषणो बोधिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो विनविक्रमः कालनेमिनावीरः शौरी शूरजलेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेवः कामपालः कामेकान्तकृतागमः हरिर्देशो भूविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मगुरुब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाब्रह्मो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्ञो महायज्ञो महाहविः स्तवयस्तवप्रियस्तोत्रं बुद्धिस्तोतारणप्रियः पूर्णपूर्णैका पुण्य पुण्यकीर्तिरनामयः मनोजवस्थितकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाहविः सद्गुरुः सद्गुरुः सत्त्वा सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयावनः भूता वासो वासुदेवः सर्वासु विलयो नलः दर्पः दर्पदो दुष्टो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकस्य वत्कर्तृं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो एकाङ्गो वराङ्गचन्दनाङ्गदीन् वीरः विषमशून्यो मृताचीलचलच्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृशो सुवीरामेलदो धन्यः सत्यमेकान्तराधरः तेजो ऋषो विदितरः सर्वशत्रुर्वामनः प्रग्रहो निग्रहो यज्ञो नैकशृङ्गो गदाध्वजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविवेकवान् समावर्तो निरुक्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शिवाङ्गो लोकसारङ्गं सुगन्धोतं दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उत्तमः सुन्दरः सुन्दो रत्नावसुलोचनः आत्मा वायसः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वपरमेश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानीः कुमुदकुन्दर कुन्द पर्जन्य पावनो निलः अमृताशो मृतपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरसिद्धो चतुर्चिच्चतुर्धामनः न्यग्रोदोदुन्दरो शक्तोच्चारो राङ्गनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैका सप्तवाहनः अमोकिरणरोचिन्दो वैरुद्धयनाशनः अनुपुषद्गुरस्थूलो गुणपिन्निर्गुणो महान् अन्तःसन्तस्वांशं प्राचंशो वंशवर्धनः मानवृच्छविदो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः